हरिः ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः 27तमं दिनम्। द्वितीयाध्यायस्य 27तमः श्लोकः। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्ये अर्थे न त्वं शोचितुमर्हसि। अस्तु, पदच्छेदः। जातस्य हि ध्रुवः मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्ये अर्थे न त्वं शोचितुम् अर्हसि। So here also I missed. अत्र सन्धिं पश्यामः चेत् ध्रुवो मृत्युः, तत्र विसर्गस्य उत्तुवे गुणादेशः, पुनः मृत्युर्ध्रुवम् इत्यत्र विसर्गस्य रेफादेशः, पुनः ध्रुवं जन्म त्वं शोचितुं तत्र अनुस्वारसन्धिः। अग्रे तस्मादपरिहार्ये तत्र जश्रुवसन्धिः तकारस्य। अपरिहार्ये अर्थे तत्र पुनः पूर्वरूपसन्धिः। अपरिहार्ये अर्थे इति पूर्वरूपसन्धिः। न त्वं शोचितुम् अर्हसि। अस्तु, अत्र पदपरिचयार्थं विशेषः न कोऽपि विद्यते। अस्तु, ध्रुवशब्दस्य अर्थः स्थिरः अथवा निश्चितः इति ध्रुवः इति उच्यते। One which is certain is ध्रुवः, ध्रुवम् इति उच्यते, विशेषणं भवति। अत्र मृत्युः ध्रुवः, तस्य विशेषणं तत्। पुनः जन्म ध्रुवं, तस्य विशेषणं तत्। and पुनः तस्मात् अपरिहार्ये अर्थे, अर्थे इत्यस्य विशेषणम् अपरिहार्ये। अत्र अपरिहार्ये इत्यस्य विवरणं न परिहार्यः अपरिहार्यः तस्मिन् इति अपरिहार्ये। पुनः तत्र परिहार्यः नाम परिहारः शक्यते इति परिहार्यः इति उच्यते। न परिहार्यः अपरिहार्यः इत्युक्ते परिहारः न शक्यते, परिहरणं न शक्यते, निवारणं न शक्यते इति तत्र अर्थः। पुनः तत्र विषयसप्तमी। पुनः अग्रे तस्मात् त्वं शोचितुं न अर्हसि। अस्तु, इदानीम् अन्वयं पश्यामः। अत्र जातस्य हि मृत्युः ध्रुवः मृतस्य च जन्म ध्रुवं तस्मात् अपरिहार्ये अर्थे त्वं शोचितुं न अर्हसि. It's a very simple and straightforward. So here certain thing we have to remember is atra dhruvaha mrityuh, tatra mrityuh uddeshah asti tatra dhruvaha iti vidheyaha. So uddesha vidheya bhavaha tatra vidyate iti jnatavyam. So we have to understand that there is a uddesha vidheya bhavaha. अतः जातस्य मृत्युः ध्रुवः तत्र ध्रुवः इति विधेयः। पुनः जन्म ध्रुवं, तत्र ध्रुवम् इति विधेयः भवति। तथैव अर्थः स्वीकरणीयः। अथवा यदि समानाधिकरणे विशेषणविशेष्यभावेन स्वीक्रियते प्रायशः सम्यक् अर्थं न बोधयेत्। अस्तु, अतः जातस्य हि मृत्युः ध्रुवः। अत्र जातस्य, अत्र जातस्य इत्येतत् पुनः विशेषणं भवति। कस्य विशेषणम् इति पृच्छामः चेत् शास्त्रदृष्ट्या अनात्मनः विशेषणं भवति। अत्र प्रसङ्गदृष्ट्या आत्मनः अपि स्वीकर्तुं शक्यते, परन्तु we ignore the atma one because it's abhipetya as we take abhipetya here according to that even atma is jayate mriyate iti uchyate. अतः अत्र आत्मनः अपि अत्र विशेषणं भवितुम् अर्हति। शास्त्रदृष्ट्या अनात्मनः अपि विशेषणं भवति। अतः वस्तुतः शास्त्रदृष्ट्या अनात्मनः भवति,
परन्तु अभ्युपेत्यवादानुगुणं तत्र आत्मनः अपि तत्र जातस्य इति विशेषणं भवितुम् अर्हति. So we are able to relate it. अतः जातस्य हि मृत्युः ध्रुवः. So one which has born, tasya mrityuh ध्रुवः. It will definitely will have some destruction or it will die for sure. तथैव मृतस्य च जन्म ध्रुवम्. मृतस्य one which is destroyed, it can come back. So मृतस्य च जन्म ध्रुवम्. तस्य जन्म अपि निश्चितं भवति. एतत् किमर्थम् अतः तस्मात्. So this is the cycle. So जातस्य मृत्युः भवति, मृतस्य जन्म भवति, पुनः जातस्य मृत्युः, मृतस्य जन्म, एवं क्रमेण भवति. अतः we cannot change this cycle. अतः तस्मात् अपरिहार्ये अर्थे, because of unchangeable nature, you don't need to, तत्र शोकः न करणीयः इति तत्र तात्पर्यम्. सो जातस्य मृत्युः अवश्यं भवत्येव, मृतस्य जन्म अवश्यं भवत्येव, एतत् पुनः पुनः भवत्येव, एतस्य परिहारः न कोऽपि विद्यते. अतः तत्र शोकः न करणीयः इति तत्र तात्पर्यम्. अत्र किं चिन्तनीयं, पुनः अनात्मदृष्ट्या एव अत्र चिन्तनीयम्. अत्र यद्यत् अस्माभिः दृश्यते, अत्र भीष्मद्रोणादयः ये सन्ति ते सर्वे केवलं शरीराणि इत्येव यदि मन्यसे, तदानीं शरीरस्य मृत्युः अवश्यं भवत्येव. इत्युक्ते शरीरस्य नाशः कदाचित् अवश्यं भवत्येव. अत्र न कोऽपि अथवा न कस्यचित् शरीरस्य जीवनम् अत्र अनन्तवत् शरीरं किमपि नास्ति. अत्र शरीरस्य मृत्युः अवश्यं भवत्येव. अतः तद् परिहर्तुं न शक्नुमः, तस्य परिहारं कर्तुं वयं न शक्नुमः. अतः तत्र शोकः एव न करणीयः. So all the sharirams, they will die or they will get destroyed at some point. We cannot change that. So it's apariharyam tad vartate. So we cannot change that. So there is no need to worry about it. So that's the answer here. So apariharyam vartate iti karanena tatra shokah na karaniyah. किमर्थम् अपरिहार्यं वर्तते? तत्र मृत्युः निश्चितं भवति अथवा इत्युक्ते नाशः निश्चितः भवति इति कारणेन तद् अपरिहार्यं वर्तते. अतः तत्र शोकः न करणीयः इति भावः. अत्र जातस्य हि मृत्युः ध्रुवः वर्तते. पुनः मृतस्य च जन्म ध्रुवम्. One which is dead, which can again come back. So this is where the Nastika Paksha cannot go with this, but this we have to take the Shastra as a pramanam here. So as per the Shastram, the Mritasya api janma bhavati iti asmabhi manyate. Parantu etattu anubhava gocharam vartate. जातस्य मृत्युः भवति इत्येतत् अनुभवगोचरं वर्तते. अत्र जातस्य इत्यनेन केवलं शरीरस्य इत्येव न, यद्यत् अत्र लोके अस्माभिः दृश्यते तत्र सर्वस्यापि नाशः कदाचित् भवत्येव इति तत्र तात्पर्यम्. इत्युक्ते व्यक्तस्य सर्वस्यापि तत्र नाशः भवति इति तत्र तात्पर्यम्. तत्तु अपरिहार्यं वर्तते. We cannot change that. अतः शोकः न करणीयः. So this is the actual meaning of this shloka. If you want to go a little further, there is a lesson that we have to take from here. अत्र क्रमः कथं भवति? अत्र कस्मिन्नपि प्रसङ्गे अत्र कोऽपि प्रसङ्गः भवतु, सः प्रसङ्गः अनुकूलः वा अनानुकूलः वा भवतु. अत्र यदि अनानुकूलः सः प्रसङ्गः भवति, प्रतिकूलः अस्ति इति चिन्तयामः, तदानीं प्रथमम् अस्माभिः किं करणीयं? तत्र अस्माभिः कश्चन प्रयत्नः करणीयः तस्य परिहारार्थं. प्रयत्ने कृते अपि सः प्रसङ्गः तथैव तिष्ठति इति चिन्तयामः चेत्, तथैव भवति चेत्, तदानीं सः प्रसङ्गः अपरिहार्यः भवति. यदि अपरिहार्यः भवति चेत् ततः परं तत्र शोकः न करणीयः. You just have to accept as it is. So this is somewhere related to the shloka number 214. शीतोष्णादीनि आगमापायिनि तत्र तितिक्षां कुरु इति तत्र उक्तम्.
Ataha, so it cannot be this. What I'm trying to say is this shloka should not be misinterpreted that everything is happening that we cannot change, so we just have to accept everything. That's not the tatparyam of this shloka. The tatparyam here is first you try with your efforts that we are going to study in the later chapters. You attempt to change that. If it is not changing, then it becomes apariharyam. So apariharyam, you can get it becomes apariharyam only when there is no parihara for it. When there is a parihara, then you apply that parihara and with your own efforts and try to change it. The moment it is not changeable, then it becomes apariharyam. Only then you have to accept it and shokaha na karani tadani. So first step is you try with your effort, try to change. If it is not changeable with your efforts, then it becomes apariharyam. Tataha param, you accept it. It's not directly go and accept it. You try effort, you put effort, and then you accept whatever the outcome is. So tatha arthaha atra avgantavyah. Ataha, so jatasya hi मृत्युः ध्रुवः मृतस्य जन्म ध्रुवं तस्मात् अपरिहार्ये अर्थे त्वं शोचितुं न अर्हसि यदि अपरिहार्यम् इति ज्ञायते तस्य अङ्गीकारः न करणीयः तस्य तितिक्षा अपि करणीया एव इति तत्र तात्पर्यम्. So this shloka is related to the 214 shloka where the titiksha is given. So this is from the perspective of anatma. अनात्मा नाम लोके यद्यद् दृश्यते तत्सर्वं तस्य सर्वस्य अपि नाशः अवश्यं भवति एव. So there is no need to worry about it. When there is no parihara for them, then there is no need to worry about it. So तथा अर्थः अवगन्तव्यः. इदानीम् अत्र भाष्यम् एकवारं पश्यामः. जातस्य हि नाम लब्धजन्मनः अतिरिक्त प्राप्तजन्मनः यः जन्म प्राप्तवान् सः लब्धजन्मनः तस्य इति लब्धजन्मनः ध्रुवः अव्यभिचारी मृत्युः मरणं ध्रुवं जन्म मृतस्य च. So it's a word by word meaning he tries to give. So जातस्य मृत्युः अव्यभिचारी वर्तते तस्य मरणं च ध्रुवम् इत्युक्ते निश्चितं वर्तते तस्मात् अपरिहार्यः अयं जन्म मरण लक्षणः वर्तते. इत्युक्ते दिस् जन्म मरण लक्षणः is अपरिहार्यः. We cannot change this. तस्मिन् अपरिहार्ये अर्थे न त्वं शोचितुम् अर्हसि. कार्यकरणसङ्घातात्मकान्यपि भूतानि उद्दिश्य शोकः न युक्तः कर्तुं यतः. ओके, शोकः न युक्तः कर्तुम् इति उक्तम्. अतः कार्यकरणसङ्घात नाम body mind complex. So कार्य नाम body and करण नाम mind and कार्यकरणसङ्घातात्मकान्यपि भूतानि उद्दिश्य. So by looking at the body mind complex of all the people, शोकः न करणीयः, शोकः न युक्तः कर्तुम् इति अत्र उच्यते. Yeah, that is all for today. Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you like this video, please like and share this video with others. धन्यवादः. वयं पुनः मिलिष्यामः.